शिव महापुराण में शिव सहस्त्र नाम का बड़ा ही महत्व है। शिव सहस्त्र नाम के पाठ से अनेक दुखों के नाश होते हैं। शिव सहस्त्र नाम स्तोत्र का पाठ करने से स्वप्न में भी दुख नहीं होता है। शिव सहस्त्र नाम की 100 आवृत्ति करने से मनुष्य का कल्याण होता है। उत्तम सहस्त्र नाम रोगों का नाश करने वाला, विद्या तथा वित्त प्रदान करने वाला, संपूर्ण अभिलाषाओं को पूर्ण करने वाला, सदा शिव भक्ति देने वाला तथा पुण्यपद है। जो मनुष्य जिस श्रेष्ठ फल की उद्देश्य करके इसका पाठ करेंगे वे उस फल को प्राप्त करेंगे। यह ध्रुव सत्य है, इसमें संदेह नहीं। जो प्रातःकाल उठकर नित्य शिव की पूजा करने के उपरांत शिव की प्रतिमा के सम्मुख या शिवलिंग के सम्मुख इसका पाठ करते हैं, शिव सहस्त्र नाम का पाठ करते हैं, उनसे सिद्धि दूर नहीं होती रहती। वह श्लोक में समस्त मनोरथों को पूर्ण करने वाली संपूर्ण सिद्धि प्राप्त कर लेते हैं और अंत में भगवान शिव के धाम को पाते हैं। शिव सहस्त्र नाम का पाठ नित्य करना चाहिए। आइए हम भी शिव सहस्त्र नाम भगवान शिव के 1000 नामों का स्मरण करते हैं, सुनते हैं। शिव हर मृड रुद्र पुष्कर पुष्पलोचन अर्थिगम्य सदाचार सर्व शंभु महेश्वर चंद्रापीड चंद्रमौली विश्वम विश्वम्भरेश्वर वेदांत सार संदोह कपाली नीललोहित ध्यानाधार अपरिच्छेद्य गौरी भर्त्रा गणेश्वर अष्टमूर्ति विश्वमूर्ति त्रिवर्ग स्वर्ग साधन ज्ञानगम दृढ़प्रज्ञ देव त्रिलोचन वामदेव महादेव पटु परिब्रह विश्वरूप विरूपाक्ष वागीश शुचिसत्तम सर्व प्रमाण संवादी वृषांक वृषवाहन ईश पिनाकी खट्वांगी चित्रवेश चिरंतन तमोहर महायोगी गोप्ता ब्रह्मा धूर्जटी काल काल कृत्तिवासा सुभग प्रणवात्मक उन्नध्र पुरुष जुष्य दुर्वासा पुरुषासन दिव्यायुध स्कंद गुरु परमेष्ठी परात्पर अनादि मध्य निधन गिरीश गिरिजाधव कुबेर बंधु श्रीकंठ लोक वर्णोत्तम मृदु समाधि वेद्य कोदंडी नीलकंठ परस्वधी विशालाक्ष मृग व्याधः धर्मधाम क्षमा क्षेत्रम भगवान भगनेत्रभित उग्रह पशुपति तार्क्ष्य प्रियभक्तः परम तप दाता दयाकर दक्ष कपर्दी काम शासन श्मशान निलय सूक्ष्म श्मशानस्थ महेश्वर लोककर्ता मृगपति महाकर्ता महोषधि उत्तर गोपति गोप्ता ज्ञानगम पुरातन नीति सुनीति शुद्धात्मा सोम सोमरत सुखी सोमपः अमृतपः सौम्यः महातेजः महाद्युतिः तेजोमय अमृतमय अन्यमय सुधापति अजातशत्रु आलोक संभाव्य हव्यवाहन लोककर वेदकर सूत्रकार महर्षि कपिलाचार्य विश्वदीप्ति त्रिलोचन पिनाकपाणि भूदेव स्वस्तिदः स्वस्तिकृत सुधी धात्रधामा धामकर सर्वगः सर्वगोचर ब्रह्मशक विश्वशक सर्ग कर्णिकार प्रिय कवि शाखः विशाखः गोशाखः शिवः विसगनुत्तमः गंगाप्लवोदकः भव्यः पुष्कलः स्थपतिः स्थिर विजितात्मा विधेयात्मा भूतवाहन सारथी सगणः गणकायः सुकीर्तिः
छिन्न संशयः कामदेव कामपाल भस्मोद्धूलितविग्रह भस्मप्रियः भस्मसायी कामी कांत कृतागम समावर्त अनिवृत्तात्मा धर्मपुंजः सदाशिवः अकल्मषः चतुर्बाहु दुरावासः दुरासदः दुर्लभः दुर्गमः सर्वायुध विशारदः अध्यात्मयोग निलयः सुतंतुः तंतुवर्धनः शुभांगः लोकसारंगः जगदीशः जनार्दनः भस्मशुद्धिकरः मेरुः ओजस्वी शुद्ध विग्रह असाध्यः साधुसाध्यः भृत्यमर्कटरूपधृक् हिरण्यरेताः पौराणः रिपुजीवहरः बलि महाह्रदः महागर्तः सिद्धवृन्दारवन्दितः व्याघ्रचर्माम्बरः व्याली महाभूतः महानिधि अमृतासः अमृतवपुः पांचजन्यः प्रभंजनः पंचविंशतितत्त्वस्थः पारिजातः परावरः सुलभः सुब्रतः शूरः ब्रह्मवेदनिधि निधि वर्णाश्रम गुरुः वर्णी शत्रुजित् शत्रुतापनः आश्रमः क्षपणः क्षामः ज्ञानवान् अचलेश्वरः प्रमाणभूतः दुर्गेयः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराशिः गुणाकरः सत्यः सत्यपरः अधीनः धर्मांगः धर्मसाधनः अनंतदृष्टि आनंदः दंडः तमयिता दमः अभिवाद्यः महामायः विश्वकर्म विशारदः वीतरागः विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः चित्तकामः अजितप्रियः कल्याणप्रकृतिः कल्पः सर्वलोकप्रजापतिः तरस्वी तारकः धीमान् प्रधानः प्रभुः अव्ययः लोकपालः अंतर्हितात्मा कल्पादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञः अनियमः नियताशयः चंद्रः सूर्यः शनिः केतुः वरांगः विद्रुमक्षभिः भक्तिवश्यः परब्रह्म मृगवाणार्पणः अनघः अद्रिः अद्र्यालयः कांतः परमात्मा जगद्गुरुः सर्वकर्मालयः तुष्टः मंगल्यः मंगलाभृतः महातपाः दीर्घतपाः स्थविष्टः स्थविरो ध्रुवः अह संवत्सरः व्याप्तिः प्रमाणं परमं तपः संवत्सरकरः मंत्रप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेताः महाबलः योगी योग्यः महातेजा सिद्धिः सर्वादिः अग्रह वसुः वसुमना सत्यः सर्वपापहरो हरः सुकीर्तिशोभनः श्रीमान् वेदांगः वेद विन्मुनिः भ्राजिष्णुः भोजनं भोक्ता लोकनाथः दुराधरः अमृतः शाश्वतः शान्तः वाणहस्तः प्रतापः वान् कमण्डलूधरः धन्वी अवाङ्मन सगोचरः अतीन्द्रियो महामायः सर्वावासः चतुष्पथः कालयोगी महानादः महोत्साहो महाबलः महाबुद्धि महावीर्यः भूतचारी पुरंदर निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् सर्वाचार्य मनोगतिः व्यहुश्रुतः अमहामायः नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरः जनकः सर्वशासनः नृत्यप्रियः नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरः बुधः मंत्रः समानः सारसंप्लवः युगादिकृद्युगावर्तः गंभीरः वृषवाहनः इष्टः अविशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपः तीर्थनामा तीर्थदृश्यः तीर्थदः अपां निधि अधिष्ठानं दुर्जयः जयकालवित् प्रतिष्ठितः प्रमाणज्ञः हिरण्यकवचः हरिः विमोचन सुरगणः विद्येशः बिन्दुसंशयः बालरूपः अवलोन्मत्त अविकर्ता गहनः गुहः कर्णं
कारणं कर्ता सर्वबन्धविमोचनः व्यवसायः व्यवस्थानः स्थानदः जगदादिजः गुरुदः ललितः अभेदः भावात्मात्मनि संस्थितः वीरेश्वरः वीरभद्रः वीरासनविधि विराट वीरचूड़ामणिः वेत्ता चिदानन्दः नदीधरः आज्ञाधारः त्रिशूली शिपिविष्टः शिवालयः वालखिल्यः महाचापः दिग्मांसुः बधिरः खगः अभिरामः सुसरणः सुब्रह्मण्यः सुधापतिः मघवान् कौशिकः गोमान् विरामः सर्वसाधनः ललाटाक्षः विश्वदेहः सारः संसारचक्रभृत् अमोघदण्डः मध्यस्थ हिरण्यः ब्रह्मवर्चसी परमार्थः परो मायी शम्बरः व्याघ्रलोचनः रुचिः विरिञ्चः स्वरबन्धुः वाचस्पतिः अहर्पतिः रविः विरोचनः स्कन्दः वैवस्वतो यामः युक्तिरुन्नतकीर्तिः सानुरागः परजन्यः कैलासाधिपतिः कान्तः सविता रविलोचनः विद्वत्तमः वीतभयः विश्वभर्ता अनिवारितः नित्यः नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवाः विश्वसः ध्येयः दुःस्वप्ननाशनः उत्तराणः दुष्कृतिः विज्ञेयः दुःसहः अभवः अनादिः भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरः रुचिरांगदः जननः जनजन्मादिः प्रीतिमान् नीतिमान् धवः वसिष्ठः कश्यपः भानुः भीमः भीमपराक्रमः प्रणवः सत्पथाचारः महाकोशः महाधनः जन्माधिपः महादेवः सकलागमपारगः तत्त्वं तत्त्ववित् एकात्मा विभो विश्वभूषण ऋषिः ब्राह्मणः ऐश्वर्यजन्म मृत्युजरातिगः पंचयज्ञसमुत्पत्तिः विश्वेशः विमलोदयः आत्मयोनिः अनाद्यन्तः वत्सलः भक्तलोकधृक् गायत्रीवल्लभः प्रांशुः विश्वावासः प्रभाकरः शिशुः गिरिरथः सम्राट् सुषेणः सुरसहस्रुहा अमोघोरिष्टनेमिः कुमुदः विगतज्वरः स्वयं ज्योतिस्तनुज्योतिः आत्मज्योतिः अचञ्चलः पिङ्गलः कपिलश्मश्रुः बालनेत्रः त्रयीतनुः ज्ञानस्कन्दो महानीतिः विश्वोत्पत्ति भगो विवस्वानादित्य योगपारः दिवस्पति कल्याणगुणनामा पापः पुण्यदर्शनः उदारकीर्तिः सद्योगी उद्योगी सदसन्मयः माली नाकेशः स्वाधिष्ठानपदाश्रयः पवित्रः पापहारी मणिपूरः नभोगतिः हृत्पुण्डरीकमासीनः शक्रः वृषाकपिः उष्णः गृहपतिः कृष्णः समर्थः अनर्थनाशनः अधर्मशत्रुः अज्ञेयः पुरुहूतः पुरुषुतः ब्रह्मगर्भः बृहद्गर्भः धर्मधेनुः धनागमः जगद्धितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतरतः ध्वनिः रागः नयनाध्यक्षः विश्वामित्रः धनेश्वर ब्रह्मज्योतिः वसुधामा महाज्योतिरनुत्तमः मातामहः मातरिश्वादभस्वानो नागहारध्रक पुलस्त्यः पुलहः अगस्त्यः जातुकर्ण्यः पराशरः निरावरणनिर्वारः वैरञ्च्यः विष्टरश्रवाः आत्मभू अनिरुद्धः अत्रिः ज्ञानमूर्तिः महायशाः लोकवीराग्रणीः वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः कल्पवृक्षः कलाधरः अलङ्करणविष्णुः अचलः रोचिष्णुः विक्रमोन्नत आयुः शब्दपतिः वेगी प्लवनः शिखिसारथिः असंसष्टः अतिथिः शक्रप्रमाथी पादपाशनः वसुश्रवाः हव्यवाहः प्रतप्तः विश्वभोजनः जप्यः
जरादिशमनः लोहितात्मा तनूनपात बृहदस्वः नभो योनिः सुप्रतीकः तमिस्सहा निदाघस्तप्नः स्वच्छ मेघ परपुञ्जरञ्जयः सुखानिलः सुनिष्पन्नः सुरभिशिशिरात्मकः वसन्तो माधवः ग्रीष्मः नभस्यः बीजवाहनः अंगिरा गुरुः आत्रेयः विमलः विश्ववाहनः पावनः सुमतिर्विद्वान् त्रैविद्यः वरवाहनः मनोबुद्धिरहंकारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्निबलाग्निधि विगालः विश्वगालवः अघोरः अनुत्तरः यज्ञः श्रेष्ठः निःश्रेयसप्रदः शैलः गगनकुन्दाभ तानवारिः अरिन्दम रजनीजनकश्चारुः निःशल्यः लोकशल्यधृक् चातुर्वेदः चतुर्भावः चतुश्चतुरप्रियः आम्नायः साम्नायः तीर्थदेव शिवालयः बहुरूपः महारूपः सर्वरूपश्चराचरः न्यायनिर्णायको न्यायी न्यायगम्यः निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डः विरूपः विक्रान्तः दण्डी दान्तः गुणोत्तमः पिङ्गलाक्षः जनाध्यक्षः नीलग्रीवः निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परम ज्योतिः पारम्पर्यफलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः परावरज्ञः वरदः वरेण्यः महाश्वनः देवासुरगुरुर्देवः देवासुरनमस्कृतः देवासुरमहामित्रः देवासुरमहेश्वरः देवासुरेश्वरः दिव्यः देवासुरमहाश्रयः देवदेवमयः अचिन्त्यः देवदेवात्मसम्भवः तद्योनिः असुरव्याघ्रः देवसिंहः दिवाकरः विबुधाग्रचरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखिश्रीपर्यतप्रियः वज्रहस्त सिद्धसंखङ्गः नरसिंह निपातना ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरः अनन्तः नग्नव्रतधरः शुचिः लिंगाध्यक्ष सुराध्यक्ष योगाध्यक्ष युगावः स्वधर्मा स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाणाध्यक्षः बीजकर्ता धर्मकृद्धर्मसम्भवः अलोभः अर्थभिक्षम्भो सर्वभूतमहेश्वरः श्मशाननिलयः चक्षः सेतुः अप्रतिमाकृतिः लोकोत्तरस्फुटलोकः त्र्यम्बकः नागभूषण अंधकारी मखद्वेषी विष्णुकंधरपातनः हीनदोषः अक्षयगुणः दक्षारी पूषदन्तभित् धूर्जटिः खण्डपरशुः सकलो निष्कलः अकालः सकलाधारः पाण्डुराभः मृडोनटः पूर्णः पूरयिता पुण्यः सुकुमारः सुलोचनः सामगेयप्रियः अक्रूरः पुण्यकीर्तिः अनामयः मनोजवः तीर्थकरः जटिलः जीवितेश्वरः जीवितान्तकरः नित्यः वसुरेता वसुप्रदः सद्गतिः सत्कृतिः सिद्धिः सज्जातिः खलकंटकः कलाधरः महाकालभूतः सत्यपरायणः लोकलावण्यकर्ता लोकोत्तरसुखालय चन्द्रसञ्जीवनः शास्ता लोकगूढः महाधिपः लोकबन्धुर्लोकनाथ कृतज्ञः कीर्तिभूषणः अन्नपायोक्षरः कान्तः सर्वशस्त्रभृताम्बरः तेजोमयोद्युतिधरः लोकानामग्रणीः अणुः शुचिस्मितः प्रसन्नात्मा दुर्जेयः दुरतिक्रमः ज्योतिर्मयः निराकारः जलेश्वरः तुम्बवीणः महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्धि अधोक्षज अव्यक्तलक्षणो देवः व्यक्ताव्यक्तः विशाम्पतिः वरशील वरगुणः सारः मानधनः मयः ब्रह्मा विष्णुः प्रजापालः हंस हंस गतिः वयः वेधा विधाता धाता सष्टा
हर्ता चतुर्मुख कैलास शिखिरावासी सर्वावासी सदा गति हिरण्यगर्भ द्रुहिणः भूतपालः भूपतिः सद्योगी योगी विद्योगी वरदः ब्रह्मणा प्रियः देवप्रियो देवनाथः देवज्ञः देवचिन्तकः विषमाक्षः विशालाक्षः वृषदो वृषवर्धनः निर्ममः निरहङ्कारः निर्मोहः निरुपद्रवः दर्पः दर्पः दृप्तः सर्वतुर्परिवर्तकः सहस्रजित सहस्रार्चिः स्निग्ध प्रकृति दक्षिणः भूत भव्य भवन्नाथ प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकायैक पंडितः निष्कंटकः कृतानन्दः निर्व्याज्यो व्याजमर्दनः सत्त्ववान् सात्त्विकः सत्यकीर्ति स्नेहकृतागमः अकम्पितः गुणग्राही नैकात्मा नैककर्मकृत् सुप्रीतः सुमुखः सूक्ष्मः सूकरः दक्षिणानिलः नन्दिस्कन्धधरः स्थूर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्त्वः गोविन्दः सत्त्ववादनः आधृतः स्वाधृतः सिद्धः पूतमूर्तिः यशोधनः वराहसङ्गधक्षङ्गी बलवान् एकनायक श्रुतिप्रकाश श्रुतिमान एक बंधु अनेककृत श्रीवत्सल शिवारंभ शांतभद्र समः यशः भूषयः भूषणः भूतिः भूतकृत् भूतभावनो अकम्पः भक्तिकायः कालहानीलिलोहितः सत्यव्रत महात्यागी नित्यशान्तिपरायणः परार्थवृत्तिवरदः विरक्तः विशारदः शुभदः शुभकर्ता शुभनामा शुभः स्वयं अनर्थितः अगुणः साक्षी अकर्ता कनकप्रभ स्वभावभद्रः मध्यस्थ शत्रुघ्न विघ्ननाशन शिखंडी कवची शूली जटीमुंडी च कुंडली अमृत्युः सर्वदृक्सिंह तेजोराशिर्महामणि असंख्येयो प्रमेयात्मा वीर्यवान् वीर्यकोविदः वैद्यः वियोगात्मा परावरमुनीश्वरः अनुत्तमो दुराधर्षः मधुरप्रियदर्शनः सुरेशः शरणं सर्वः शब्दब्रह्मा सतां गतिः कालपक्षः कालकालः कङ्कणीकृतवासुकिः महेश्वासः महीभर्ता निष्कलङ्कः विशृङ्खलः द्युमणिस्तरणिः धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः स्तुत्यः व्यूढोरस्कः महाभुजो सर्वयोनितिरातङ्क नरनारायणप्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यङ्गव्यङ्गनाशनः स्तभ्यस्तवप्रियः स्तोताव्यासमूर्तिः निरङ्कुशः निरबध्यमायोऽम्बायः विद्याराशिरसप्रियः प्रशान्तबुद्धिः अक्षुण्णाः सङ्ग्रही नित्यसुन्दरः वैयाघ्रधुर्यः धात्रीशः साकल्यः सर्वरीपतिः परमार्थगुरुर्दत्तः सूरिः आश्रितवत्सलः सोमः रसज्ञः रसदः सर्वसत्त्वावलम्बनः। ओम नमो भगवते वासुदेवाय।